नैनं छिन्दन्ति सहस्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अछेद्यो येम दाह्यो येम क्लेद्यो शोषयेव च नित्यसर्वगतस्थाणो रचलोऽयं सनातनः अव्यक्त्यो येम चिन्त्यो येम विकार्यो येमुच्यते तस्माद्देवं विदितैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि तुं महाबाहो नैव शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थेन त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिवेदनः आश्चर्यवत् पश्यन्ति काश्चिदेनामाश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैनमन्यं शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्मार्थे युद्धश्रेयो नित्यक्षत्रियस्य न विद्यते यदृच्छा चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिय पार्थे लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययम् सम्भापितस्य चाकीर्तिं मरणादतिरिच्यते भयाद्रोणद्रुदुपरतं मस्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्य बाधांस बहून् वदिष्यन्ति तवाहितः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभालाभ जया जयौ ततो युद्धाय युजस्व नैव पापमवाप्स्यसि यसा ते भीता सांख्ये बुद्धिर्योगे तुमाश्रणौ बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमनाशोऽस्ति प्रत्यावायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्राहेते महतो भयात् व्यवसायात्मिका बुद्धिर्यकेह कुरु नन्दन बहुशाखा हनन्तः स बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचं प्रपद्यन्ते विपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलं प्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तपापहृतचेतसां व्यवसायात्मिका बुद्धिर्समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुनः निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योग क्षेमात्मवान् यावनार्थ उदपादे पाने सर्वतः प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः
कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म हेतु फल हेतुर्भूमा ते संगतस्कर्मणि योगस्थ कुरु कर्माणि संगम त्यक्त्वा धनञ्जय सिद्ध सिद्ध समो भित्त्वा समत्तो योग उच्यते दूरेण ह्यावरं कर्म बुद्धियोग धनञ्जय बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धियोगो जता जहातिह उभेषु कृतदुष्कृते तस्मात् योगाय युज्यस्यो योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिण जन्मबन्ध विनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समादा वचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थिति प्रज्ञस्य का भाषा समाधिस्थ केशव स्थितधिं किं प्रवासेस्त किमासीत व्रजेत किम्। श्री भगवान् वाच प्रजाहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन् एवा मनात् तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेषु मनुद्विग्नमनः सुखेषु विगतस्पृह वितराग भय क्रोध स्थितिधीर्मुनि उच्यते यः सर्वत्र नाभिस्ने हस्ततत्प्राप्य शुभाशुभं नाभिनन्दति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मोऽङ्गानिव सर्वश इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः सरसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते यत्ततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथिनी हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशेहि यत्सेन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्ते सुपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोह सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशाद् बुद्धिनाशो बुद्धिनाशात् प्रणश्यतिः रागद्वेषविषयैर्युक्तस्तु विषयान् इन्द्रियसरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिर्पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावभिवाम्भसिः तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियार्थेभ्यः
तस्य प्रज्ञा प्रतिष्ठिता न या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां स जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणा मचला प्रतिष्ठं समुद्र पाप प्रविशन्ति यद्दत् तदत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामिः विहाय कामान् य सर्वान् पुमां चरति निःस्पृह निर्ममो निरहङ्कार स शान्तिमधिगच्छति यसा ब्राह्मी स्थिता पार्थः नैनां प्राप्य विमुह्यति स्थित्वास्याम् अन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति।